अदत्ता जानगित्येव निबद्धैश्चोपलक्षिता दीप्यमानेन तुलाङ्गूले न मां दहति भावकः हृदयं च बृहृष्टं मे वातासुरभिगन्धिनः दैर्निमिद्धैर्दृष्टार्थैः कारणैश्च महागुणैरिषिवाग्यैश्च सिद्धार्थैरभवं सृष्टमानस पुनर्दृष्ट्वा च वैदेहीं विसृष्टश्च दयाबुन ततः पर्वतमासाद्य दद्रारिष्टमहं पुनः प्रतिप्लवनमारेव युष्मद्दर्शन काङ्क्षया ततः पवनचन्द्रार्ग सिद्धगन्धर्वसेवितं पन्दानमहामाग्रम्य भवतो दृष्टवानिह राघवस्य प्रभावेन भवतां चैव तेजसा सुग्रीवस्य च कार्यर्थं मया सर्वमनुष्ठितं एतत् सर्वं मया तत्र यदा वधूपवादितम् अत्र यन्न कृतं मे शेषं तत्सर्वं क्रियतामिति इत्यार्षे श्रीमद् रामायणे वाल्मीकिये आदिकाव्ये चतुर्विंशतिसहस्रीकायां संहितायां सुन्दरकाण्डे हनुमद्वृत्तान्त नुगदनं नाम अष्टपञ्चशः सर्गः।